नारायणाय नमः। ओम मा गणानन्त्वा गणपति गवामहे प्रियाणन्त्वा धीमति गवामहे निधीनान्त्वा निधिपति गवामहे वसो आहमजादिगतमातमजादिगतं मा गायते दिव्यगतं शुभं ध्यादाभ्यदृष्ण्यात्मसुखीवे तन्यन्त्वा विविधाजा चतुपदास्त्रिपदाजा चक्रपदाः विछन्दाजा सन्दाः सूचीभिः तन्यन्त्वा सोमाः छन्दस आवृतः स प्रमादिकया दैव्याः पूर्वेखां बन्दामनुष्यधीरा अन्वादेविनेरस्योनस्मिन्नां यजाकृतो दूरमुदैदैवं तदुषुतदैवैति दूरं गमन् ज्योतिका ज्योतिरेकं तन्मे मनः शिवसङ्गपमस्तु येन कर्माणपतो मनीषिणो जनेषिणवन्ति विदते कुदीराः यदपूर्वं चक्षमन्तः प्रजानां तन्मे मनः शिवसङ्गपमस्तु येन कर्माणपतो मनीषिणो जिनेषिणवन्ति विदते कुदीराः यदपूर्वं चक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पो संज्ञानमुदते ज्योतिरन्तरमिदं प्रजा सोजस्मान्नरिते किञ्चन कर्मक्रियते तन्मे मनः शिवसङ्कल्पमस्तु यद्विज्ञानमुदचेतो ज्योतिरन्तरमिदं प्रजा सोजस्मान्नरिते किञ्चन कर्मक्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यद्गृहीतं तेन सर्वं माजेन स्थायते सपहोता तन्मे मनः शिवसङ्कल्पमस्तु तस्मिन् दिशः सामजयोगुं यस्मिन् प्रतिष्ठितासनाभाविवाराः यस्मिन् चित्तगोदरमोदं प्रजानां तन्मे मनः शिवसङ्कल्पस्तु सुखारतिरश्वानो जन्मनुख्याने नीयते भीष्मभिर्वाजिन इव इदमतिष्ठञ्जलजिरञ्ज विषन् तन्मे मनः शिवसङ्कल्पमस्तु ओम मा शासते रेखा पुरुषासा साक्षाः सहस्रपाता भूमिगोदर सत्तिस्वादविषसाङ्गुलं मा पुरुष एवेद भूतपञ्चभूतं यजमाभ्यं मा उदामितसेतानुदन्तीनाशिरोहति एतावानपि महिमातो जाया